ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 12 श्लोका 8। अन्तर्जलम् अन्तर्जलं तदनु तदनु सङ्कुलनक्रचक्रम् सङ्कुलनक्रचक्रम् अन्तर्जलं तदनु अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् सङ्कुलनक्रचक्रम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् भ्राम्यत् तिमिङ्गिल तिमिङ्गिल कुलं कुलं भ्राम्यत् तिमिङ्गिल कुलं भ्राम्यत् तिमिङ्गिल कुलं कलुष उर्मिमालं कलुष उर्मिमालं कलुषोर्मिमालं कलुषोर्मिमालं भ्राम्यत् तिमिङ्गिल कुलं भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालं कलुषोर्मिमालं भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालं भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालं भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् आविश्य आविश्य भीषणरवेण भीषणरवेण रसातलस्थान् रसातलस्थान् आविश्य भीषणरवेण आविश्य भीषणरवेण रसातलस्थान् रसातलस्थान् आविश्य भीषणरवेण रसातलस्थान् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् आकम्पयन् वसुमतीं वसुमतीम् अगवेशयः अगवेशयः आकम्पयन् आकम्पयन् वसुमतीम् अगवेशयः वसुमतीम् अगवेशयः वसुमतीमगवेशयः वसुमतीमगवेशयः त्वं त्वं वसुमतीमगवेशयः त्वं वसुमतीमगवेशयः त्वं वसुमतीमगवेशयस्त्वं वसुमतीमगवेशयस्त्वम् आकम्पयन् वसुमतीमगवेशयस्त्वम् आकम्पयन् वसुमतीमगवेशयस्त्वम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत् तिमिङ्गिल कुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम्।
अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यक्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यक्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम्